गणेशपुराणं क्रीडाखण्ड षट्सप्ततितमोऽध्यायः। विष्णोः पराक्रमः। कावच वैकुण्ठे सुखमासीनम् आगतो मरसंयुतः हरिर्हरिं नमस्कृत्य निजगाद प्रयोजनम्। इन्द्रवाच किं न जानासि गोविन्द सिन्धुदैत्यकृतमिमाम् आपदं नो मरावत्यां दुष्टैराक्रमणं कृतम्। तेन सार्धं कृतं युद्धं यथाशक्ति सुरैः सह न स जेतुं क्षमो दैत्योऽतस्त्वां शरणमन्विया। न त्वां विना गतिर्नोऽस्ति सर्वदा त्वं गतिर्हीनः। निर्दोलयैनं नो देयि स्थानानि जगदीश्वर। कवच श्रुत्वा हरिवचो विष्णुश्चिन्ताश्चर्यसमन्वितः उवाच तं न भिक्कार्या प्रविज्येष्ये सुरंशनात्। एवमुक्त्वा हृषीकेशो रुरोह निजवाहनम् तदुड्डानेन च तदा चकम्पे भुवनत्रयम्। पतित अवनौ वृक्षाः पक्षिवृन्दसमन्विताः किरीटकुण्डलधरो वनमालाविभूषितः। कस्तुभार्चिर्लसद्वक्षाः कस्तूरीतिलकोज्ज्वलः शङ्खचक्रगदापद्महस्तो यातमरावतीम्। ज्ञात्वा देवगणान् प्राप्तान् गरुडासनसंयुतान् युद्धाय जग्मुरसुरा नानाशस्त्रधरास्तदा। धनुश्चक्रधरो दैत्यः स तूर्णो हयसङ्गतः सिन्दूरप्यगतो रोषात् योद्धुः कामो महाबलः। ततः कुबेरो वरुणो वायुरग्निपुरन्दरः सोमो मित्रश्च भौमश्च नासत्यो मदनोऽपि च। ततो भवद्वन्द्वयुद्धं सिन्धुदैत्ये पुरस्थिते प्रचण्डो वरुणेनाजो कमलेन च यक्षराट्। वृत्रेण शतयज्वा च निशुम्भपवनेन च शुम्भोऽपि युयोधे तत्र विष्णुना प्रभविष्णुना। वह्निश्चण्डेन मुण्डेन सोमश्च युयुधे भृशम् कदम्बेन च भौमश्च मदनेन च शम्बरः। नासत्यो कालदैत्य सर्व एव च सैनिकाः शस्त्रैरस्त्रैः प्रजग्नुस्ते मर्मस्थानानि चासकृत्। केचित् युयुधिरे मल्ललीलया युद्धदुर्मदाः परस्परं शस्त्रघातैः केचित् तत्र प्रपेदिरे। मृता मुमुशम्ब केचित् व्यङ्गाश्चैव वल्गिरे जयं पराजयं तेन प्रापुः क्वचित् कमेव च। ततो वृत्रासुरशक्रः
चक्रमहनन्मुष्टिघाततः मस्तकं मस्तकेनैव निजघ्नतुरतौजसा एवं हस्तेन हस्तं च पादं पादेन जघ्नतुः एवं हस्तेन हस्तं च पादं पादेन जघ्नतु वक्षस्थलेन वक्षश्च ततो वज्रेण सोहनात् जघान वृत्रशक्रं तं सोपतन्मूर्छितो भुवि यावत् पलायति पुरो वमन् रक्तं मुखाद् बहु ततः पपात भूपृष्ठे हतो मूर्च्छा गतो भृशम् पुनः संज्ञामवाप्यैव वज्रकल्पेन मुष्टिना जघान वृत्रशक्रं तं सोपत मूर्छितो भुवि यावत् पलायति सुरो वमन् रक्तं मुखाद् बहु तावदैत्या योद्धुकामाः समीयो सर्वतो दिशम् दृष्ट्वा पराक्रमं तेषां मघवान्तर्दधे तदा एवं ये द्वन्द्वयुद्धं कुर्वन्तो देवतागणाः ते सर्वे भग्नदर्पास्तु पलायनम् अकुर्वत एवं देवेषु भग्नेषु गरुडं प्राहिनोद्धरिः चक्रदीप्त्या स्वदीप्त्या च भासयन् विदिशो दिश अहनचक्रधरावेर्देत्यश्रेणीरणिकष केचिद् भग्नाननादैत्या केचिद् भग्नशिरोधरा केचिच्च शतधा जाता शीर्णजाणूरो बाहव केचिच्च शरणं याता न ममार जनार्दनः सर्वे महाबलादैत्या मुक्तिं हरिहता गता मेधो मांसवः नद्यः सद्यस्तत्र प्रवर्तिताः ततः शङ्कानिनादेन हरिः सर्वं व्यनादयत् एवं जयति गोविन्दे सर्वे शुम्भादयोऽसुराः तमेव योद्धुमायाता द्वन्द्वयुद्धं विहाय तत् विराड्रूपेण भगवान् धृत्वा तांश्चतुरोऽसुरान् भिण्डिपालेन पाषाणं यथा क्षिपति मानवः तथा चण्डं च मुण्डं च निशुम्भं शुम्भमेव च भ्रामयित्वा क्षिपद्दूरे मध्ये कृत्वा सरिद्वरां ते मूर्च्छां परिभूयैव पुनश्च वाहिनीं गताः हृदि प्रचण्डं पृष्ठे तु वृत्रं मुष्टे प्रहारतः जघान हरिरव्यग्रः कालं कमलमेव च भौमासुरं च शिरसि कदम्बं चक्रघाततः कोलासुरं च गदया विव्याध हृदि माधवः ततः सिन्धुरगातूर्णं कृतः कोलाहलारवः दिगन्तान्नादयन् प्रोचे बलं ते दर्शितमरे ममापि पौरुषं पश्य न च गन्तुं त्वमर्हसि न मे दृष्टिगतो जीवन् रिपुर्याति कदाचन भूतभव्य भविष्यज्ञ किं पूर्वं न विचारितम्
यस्य शब्देन च भृशं कम्पते भुवनत्रयम् तत्पुर कथयामातः गद्योत इव भूषणम् ततोऽमरगणा प्रोच्चुर्वल्गन्तं सिन्धुदैत्यपम् शूराणये प्रजल्पन्ते दर्शयन्त्येव पौरुषम् अस्माकं नारेराज्ञा नो चेत्त्वं शतधा भवेः अस्माकं नारेराज्ञा नो चेत्त्वं शतधा भवेः इति श्रीगणेशपुराणे क्रीडाखण्डे 670तमोऽध्यायः।